ॐ श्री गणेशाय नमः। भगवते श्री सांब सदाशिवाय नमः। अथ रुद्रीपाठः। ध्यानम्। ॐ मङ्गलं भगवान् शम्भुः, मङ्गलं वृषभध्वज, मङ्गलं पार्वतीनाथ, मङ्गलाय तनोहरः। भगवते श्री पंचेश्वराय नमः। अथ षडङ्गन्यासः। हरिः ओं मनोजूतृजुखतामाजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं यज्ञगुं समिमं दधातु। विश्वे देवास इहमादयन्तामों प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासं। जिह्वा इव प्रभयामुज्जिहानाः प्रभानवः। शिश्रते नाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो वरतिं पृथिव्या वैश्वानरमृतया जातमग्निं। कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः। ॐ शिखायै वसट। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम्। उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात्। संबाहुभ्यां धमतिशम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट। ॐ मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वे खुरीरिखः। मानो वीरानुद्रभामिनो वधीर्हविखवन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। अथ ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं। रत्नाकल्पोज्ज्वलाङ्गं परशुमृगबराभीतिहस्तं प्रसन्नं। पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं। विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। भगवते श्री पंचेश्वराय नमः। हरिः ओं गणानां त्वा गणपतिगुं हवामहे। प्रियाणां त्वा प्रियपतिगुं हवामहे। निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप् जगत्यनुष्टुप् सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा। द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा। सह स्तोमाः सह छन्दशयावृतः सह प्रमारिखयः सप्तदेव्याः। पूर्वेखां पन्थामनुदृश्य धीरा अनुवालेभिरेरथ्यो नरस्मिन्। जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति। दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः। यदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं। येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः। यस्मिन् चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरसवानिव जन्मनुख्याने नीयते भीषुभिर्वार्जिनैव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु।
हरिः ओम सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वस्येषानो यदन्येनातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोस्येह भवत्पुनः ततो विख्वं विक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संवृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावोह जज्ञिरे तस्मात् जाता अजावयः तं यज्ञं बरेः प्रोक्षन् पुरुखं जातमग्रतः तेन देवाय जन्तसाध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पदिवाङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुं शीष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इधमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवधनन् पुरुखं पशुं यदनेन यजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन् जस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओम नमस्ते रुद्रमन्यवौ तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिचाकसीः जामिखुं गिरिसन्त हस्ते बिभर्षस्तवे शिवाङ्गिरितृताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्चा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमनाशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिखक अहिंश्च सर्वाञ्जं भयः सर्वास्य जातु धान्यो धराचिः पराशुव असौजस्ताम्रो वरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जां जास्यते हस्तैखवः पराता भगवो वप विद्यन् धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज
परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजैखुदिस्तवारे अस्मन्निधेहि तम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य शल्यानां मुखा शिवो नः शुमना भव नमस्तयायुधाय न तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तो केतनये मानयायुखिमानो गोखुमानो असुवे खुरीरिखः मानो वीरानुद्रभामिनो वधीरविकमन्तः सदमित्वा हवामहे हरिः ओं वयगुं सोमव्रते तव मनस्तनूखु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभागया खुस्ते पशुः अवरुद्रमदीमहजवदेवं त्र्यम्बकम् यथानो वस्य संस्करद्यथानः श्रेयसंस्करद्यथानो व्यवसाययात्त भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवततधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपश्य त्रायुखं यद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखं शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्या युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ओं स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओं विष्णोरराटमसि विष्णोः विष्णप्थेस्थो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ओं अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ओं शिवो नामाशिष्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्या युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओं विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रं तन्नयासुव ओं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओं सर्वेखां वा एकवेदाना गुंरसो यस्साम सर्वेखां एवैनमेतद्वेदाना गुंरसेनाभिखिञ्चति हरिः ओं मनोजूतृजुखतामाजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं जज्ञगुंसमिमं दधातु विश्वे देवास इहमादयन्तामों प्रतिष्ठा ओं हृदयाय नमः ओं अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम् जह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिश्रते नाकमच्छ
ॐ शिरसे स्वाहा ॐ मूर्धानन्दिवो वरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः ॐ शिखायै वसट ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु ॐ कवचाय हुम ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतष्पात् सम्बाहुभ्यां धमतिशम्पतत्रैर्द्यावा भूमि जनयन् देव एकः ॐ नेत्रत्रयाय वौषट ॐ मानस्तोकेतनये मान आयुखिमानो गोकुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखवन्तः सदमित्वा हवामहे ॐ अस्त्राय फट् अथ ध्यानम् ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगबराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्री पंचेश्वराय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुब्जगत्यनुष्टुप् पंक्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दशयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अनुवालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः यदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिन् चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरसवानिव जन्मनुख्याने नीयते भीषुभिर्वार्जिनैव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वस्येषानो यदन्येनातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोस्येहा भवत्पुनः ततो विख्वं विक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्य तपश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संवृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवाय जन्तसाध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाभ्य कल्पयन्
मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पदव्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुं शीष्णोर्द्यौहौ समवर्तत पदभ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवाजज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इधमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञन्तन्वानानवधनन् पुरुखं पशुं जदनेन जदनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन् जस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तं इष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओं नमस्ते रुद्रमन्यवौ तोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिचाकसीः जामिखुं गिरिसन्त हस्ते बिभर्षस्तवे शिवाङ्गिरित्रिताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्चा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिखक अहिंश्च सर्वाञ्जं भयः सर्वास्य जातु धान्यो धराचिः पराशुव असौजस्ताम्रो वरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जां जास्यते हस्तैखवः पराता भगवो वप विद्यन् धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्तयायुधायान तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तो केतनये मानयायुखि मानो गोखुमानो असुवे खुरीरिखः मानो वीरानुद्रभामिनो वधीरविकमन्तः सदमित्वा हवामहे हरिः ओं वयगुं सोमव्रते तव मनस्तनूखु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभागया खुस्ते पशुः अवरुद्रमदीमहजवदेवं त्र्यम्बकं यथा नो वस्य संस्करद्यथा नः श्रेयसंस्करद्यथा नो व्यवसाययात्
भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवततधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं यद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखं शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्या युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमसि विष्णोः इष्णप्थेस्तो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्या युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रं तन्नयासुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदाना गुंरसो यस्साम सर्वेखां एवैनमेतद्वेदाना गुंरसेनाभिखिञ्चति हरिः ओम मनोजूतृजुखतामाजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं यज्ञगुं समिमं दधातु विश्वे देवास इहमादयन्तामों प्रतिष्ठा ओम हृदयाय नमः ओम अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासं जह्वा इव प्रभयामुज्जिहानाः प्रभानवः शिश्रते नाकमच्छ ओम शिरसे स्वाहा ओम मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः ओम शिखायै वसट ओम मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु ओम कवचाय हुम ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतश्पात् संबाहुभ्यां धमतिशम्पतत्रैर्द्यावा भूमि जनयन् देव एकः ओम नेत्रत्रयाय वौषट ओम मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखवन्तः सदमित्वा हवामहे ओम अस्त्राय फट् अथ ध्यानम् ओम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं
परसुमृगबराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्री पंचेश्वराय नमः। हरिः ओं गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दशयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अनुवालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिन् सिद्धगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरसवानिव जन्मनुख्याने नीयते भीषुभिर्वार्जिनैव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओं सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वस्येषानो यदन्येनातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोस्येह भवत्पुनः ततो विख्वं विक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संवृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावोह जज्ञिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्तसाध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुं शीष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञं तन्वानानवधनन् पुरुषं पशुं यदनेन यजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैर
रसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन् जस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तं इष्णन्निखाण मुम्मैखाण सर्वलोकं मैखाण हरिः ओं नमस्ते रुद्रमन्यवौ तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिचाकसीः जामिखुं गिरिसन्त हस्ते बिभर्षस्तवे शिवाङ्गिरित्रिताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्चा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमनाशत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिखक अहिंश्च सर्वाञ्जं भयः सर्वास्य जातु धान्यो धराचिः पराशुव असौजस्ताम्रो वरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजयस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजयन् धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौजैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्तयायुधाया न तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्ष्यन्तमुतमानौक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तो केतनये मानयायुखि मानो गोखुमानो असुवे खुरीरिखः मानो वीरानुद्रभामिनो वधीरविकमन्तः सदमित्वा हवामहे हरिः ओं वयगुं सोमव्रते तव मनस्तनूखु बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभागया खुस्ते पशुः अवरुद्रमदीमहजवदेवं त्र्यम्बकम् यथा नो वस्य संस्करद्यथानः श्रेयसंस्करद्यथानो व्यवसाययात्त भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवतत धन्वापि नाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपश्य त्रायुखं यद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखं शिवो नामासि सुवदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्या युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ओं स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओं विष्णोरराटमसि विष्णोः विष्णप्थेस्तो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ओं अग्नि
अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम। ओम शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्य युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। ओम विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रं तन्नयासुव। ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम सर्वेखां वा एकवेदाना गुंरसो यस्साम सर्वेखां एवैनमेतद्वेदाना गुंरसेनाभिखिञ्चति। ओम शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टसुशान्तिर्भवतु। नमः पार्वतीपतये हर हर महादेव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन कृतेन श्री रुद्रीपाठकर्मणा श्री भवानी शंकर महारुद्रः प्रीयतां न मम। ओम श्री सांब सदा शिवार्पणमस्तु। हर हर महादेव हर हर महादेव हर हर महादेव शंभो। भगवते श्री पंचेश्वराय नमः।